ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। तत्र गतपाठे अस्माभिः किं किं पठितम् एकवारं स्मर्तव्यं तद्वर्तते। वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य समासाश्रयविधिप्रकरणे वयं भवामः। अस्य च प्रकरणस्य तृतीयः पाठः प्रवृत्तः गतपाठः। तस्मिन् प्रकरणे अस्माभिः नद्याः शेषस्यान्यतरस्याम् इति सूत्रं पठितम्। अङ्यन्तनद्याः ङन्तस्य एकाचश्च घादिषु ह्रस्वो वा स्यात् इति तदर्थः ज्ञातः। ब्रह्मबन्धुतरा ब्रह्मबन्धूतरा इति उदाहरणद्वयं विकल्पेन दृष्टम्। अन्यानि अपि उदाहरणानि स्त्रीतरा स्त्रीतरा इति दृष्टानि इति उदाहरणद्वयम् इतोपि दृष्टं। ततः वार्तिकं किञ्चन पठितं कृन्नद्याना इति। तत्र नाम कृदन्ताया नदी तस्याः ह्रस्वः न भवति इति वक्तव्यम् इति वार्तिकस्य अर्थः। लक्ष्मीतरा इति उदाहरणं साधितम्। ततः परम् उगितः पराया नदी तदन्तस्य घादिषु ह्रस्वो वा स्यात् इति दृष्टं। विदुषितरा विद्वत्तरा इति रूपद्वयं साधितं। नाम अयं ह्रस्वः विकल्पेन पक्षे तु पुंवद्भावः भवत्येव इति दीक्षितप्रतिपादनं। ततश्च वृत्त्यादिषु विदुषीतरा इति अपि यदुदाहरणं दत्तं तन्निर्मूलं। नाम भाष्ये अनारूढम् अथवा भाष्ये तद्विषये नोक्तम् इति कृत्वा तस्य असाधुत्वं कथितवान् ग्रन्थकारः। तत्र टीकाविमर्शपूर्वकं काशिकाग्रन्थपूर्वकं च अस्माभिः विदुषीतरा इति उदाहरणस्य विस्तरेण अस्माभिः चर्चा कृता। तत्र पुंवद्भावः अपि काशिकाकारेण अनुमतः वर्तते। अतः उदाहरणत्रयमपि तन्मते अस्ति। व्याख्यात्रा तु किञ्चित् अधिकः एव प्रयासः कृतः। विद्वच्छ्रेयसोः पुंवत्वं न वक्तव्यम् इति उक्त्वा इति वार्तिकं तु तत्र न दृश्यते। तत्र तु विकल्पेन पुंवत्वं वक्तव्यम् इति दृश्यते। अतः तत्र व्याख्यातुः अत्र कर्तव्यः अस्ति परिष्कारः। अस्तु। मूले या उक्तिः यदुक्तं तद् दीक्षितमतं युज्येत यदि भाष्ये अयं सिद्धान्तः नास्ति। परन्तु भाष्ये अयं सिद्धान्तः नास्ति इत्यपि पर्याप्तं नास्ति। वाङ्मये यदि विदुषीतरा इति प्रयोगः नास्ति तर्हि वयं निश्चयेन वक्तुं शक्नुमः दीक्षितस्य अयं विश्वासः स्यात् यत् सः वाङ्मये एतादृशं प्रयोगं न क्वापि पश्यति इति कृत्वा तत्र नाम अस्य प्रयोगस्य सः असाधुत्वं प्रतिपादितवान्। पुनः भाष्ये अपि न चर्चितम् इति तस्य विश्वासः कश्चन। अस्तु, अस्माभिः सर्वेषां मतानि श्रुतानि ज्ञातानि। तर्हि इतः परं यथा योग्यम् अस्माभिः व्यवहर्तव्यं भवति इति एतावान् विषयः अस्माभिः गतपाठे पठितः। तदधुना समासाश्रयविधिप्रकरणस्य चतुर्थः पाठः भवत्यारब्धः। अस्मिन् चतुर्थे पाठे वयं तत्र सूत्रं पठिष्यामः अग्रिमं। तत् सूत्रं भवति हृदयस्य हृल्लेखयदङ्लासेषु इति। सूत्रस्य पदच्छेदं पश्यामः। सूत्रे हृदयस्य इति प्रथमं पदं वर्तते षष्ठ्यन्तं।  द्वितीयं पदं भवति हृत् इति।   द्वितीयं पदं भवति हृदयस्य हृल्लेखयदङ्लासेषु इति।    द्वितीयं पदं भवति हृदयस्य हृल्लेखयदङ्लासेषु इति।    द्वितीयं पदं भवति हृत् इति।    द्वितीयं पदं भवति हृत् इति।
तृतीयं पदं भवति लेखयदण्लासेषु इति। तृतीये पदे तत्र सप्तमी विभक्तिः भवति, बहुवचनञ्च तत्र भवति इति। समीचीनं। तर्हि विग्रहः द्रष्टव्यः। लेखयदण्लासेषु इति अस्ति समस्तपदं। तस्य समस्तपदस्य कथं विग्रहः कर्तव्यः इति चेत् तत्र लेखश्च यच्च अणच लासश्च। लेखयदण्लासाः तेषु, लेखयदण्लासेषु इति सप्तमी विभक्ति भवति, बहुवचनञ्च भवति। समीचीनं। तत्र अलु उत्तरपदे इत्यस्मात् उत्तरपदे इत्यस्य पदस्य अनुवर्तनं भवति। समीचीनम्। अस्तु, इदानीं सूत्रार्थप्रपञ्चं प्रवेष्टव्यम् अस्ति। किं कथयति व्याख्याता तत् पश्यामः। हृदयस्य प्रियं हृत्यं नैव हृदयस्य कथयति। लेख यत् अण् लास एषु परेषु हृदयस्य हृदादेशः इत्यर्थः। नाम एतेषु, एते यत् परिगणिताः अत्र कति सन्ति? एते चत्वारः किल। लेख यत् अण् लास, नाम एते यदा परतः भवन्ति तदा हृदय इति अकारान्तः यः शब्दः वर्तते नपुंसकलिङ्गे यः श्रूयते तस्य हृत् इति आदेशः भवति इति तत्र सूत्रस्य अर्थः भवति। एवं किल। मूले सूत्रार्थः उक्तः वा इति चेत् पश्यन्तु। नैव, सूत्रार्थः मूलेपि नोक्तः, सूत्रार्थः स्पष्टः अस्ति इति। व्याख्यात्रा तु स्पष्टतया सूत्रार्थोऽपि उक्तः। लेख यत् अण् लास एषु परेषु हृदय इति शब्दस्य हृत् इति आदेशः भवति इति। समीचीनम्। तर्हि अत्र उदाहरणानि क्रमशः अस्माभिः वर्तन्ते साधनीयानि। समीचीनम्। अस्तु, प्रथमम् उदाहरणं दत्तं। किमस्ति? हृदयं लिखति इति हृल्लेखः इति। तत्र प्रथमः शब्दः लेख इति शब्दः अस्ति खलु। अतः तत्र अस्य हृदयं लिखति इति हृल्लेखः इत्येव कथयति व्याख्यातापि। अत्र नास्ति विशेषः। तत्र लिखति इति लेखः, हृदयं लिखति, तत्र हृदयस्य लेखः हृल्लेखः इति तत्र विग्रहः कर्तव्यः। अथवा नैव, प्रकारान्तरेण अपि अत्र अस्य रूपसाधनस्य आरम्भः कर्तुं शक्यते। हृदयं लिखति इति हृल्लेखः इत्यत्र उपपदसमासः वक्तव्यः। तत्र हृदय इति कर्म उपपदे सति, हृदय अम् इति उपपदे सति, लिख् इति धातोः कर्मण्यण् इत्यनेन सूत्रेण अण् इति प्रत्ययः विधीयते। अतः हृदय अम् लिख् आ। कुम्भकारः इति साधितं खलु अस्माभिः पूर्वम् उपपदमतिङ् इत्यादिषु। तद्वदेव अत्रापि अस्माभिः प्रक्रियायाः क्रमः ज्ञातव्यः। अतः हृदय अम् लिख् अण्। पुगन्तलघुपदस्य च इत्यनेन सूत्रेण लिख इत्यत्र विद्यमानः यः इ इति वर्णः, तस्य इ वर्णस्य स्थाने ए इति भवति। अतः हृदय अम् लेख् अ। समीचीनं। प्रकृते तदेव या विभक्तिः अस्ति, नाम
द्वितीया श्रूयते खलु अत्र हृदयम् इति, सा कर्मणि द्वितीया वर्तते। अतः कर्तृकर्मणोः कृति इत्यनेन तस्याः कर्मणि द्वितीयायाः स्थाने षष्ठीविभक्तिः भवति, नाम कर्मणि षष्ठीविभक्तिः भवति। अतः हृदयस्य लेखः, अतः तत्र हृदयङस् लेखसु एवं रीत्या विग्रहः क्रियते। समीचीनं। गतिकारकोपदानां कृद्भिः सह समासवचनम् इति परिभाषां पुरस्कृत्य उपपदमतिङ् इत्यनेन सूत्रेण अत्र समासः, ततश्च अत्र स्थितिः लभ्यते हृदयलेख। हृदयलेख इत्यवस्थायाम् अत्र हृदयस्य हृल्लेखयदण्लासेषु इति यत् सूत्रं वर्तते, तेन सूत्रेण हृदय इति शब्दस्य स्थाने हृद् इति आदेशः। एवं किल, दकारान्तः अयम् आदेशः। अतः तत्र हृद् लेखः इत्यवस्थायां तोर्लि इति किञ्चन सूत्रं सन्धिप्रकरणे अस्माभिः पठितं, तेन दकारस्य स्थाने ल इति आदेशः भवति। हृल् लेखः, हृल्लेखः यथा तद्लयः, तत्र तद् इति दकारान्तः शब्दः परसवर्णत्वेन तत्र लत्वमेव प्राप्नोति स्म, तद्वद् अत्रापि। अतः हृद् लेखः हृल्लेखः इति सिद्ध्यति उदाहरणम्। समीचीनं। तत्र हृदयस्य पीडा इत्यस्मिन् अर्थे प्रयुज्यते अयं शब्दः लक्षणया इति तत्र अन्ये व्याख्यातारः प्रतिपादयन्ति, अथवा सन्दर्भानुसारं भिन्नार्थः अपि कदाचित् स्यात्, तदर्थं वाङ्मये प्रयोगः द्रष्टव्यः। अस्तु, अग्रे तदेव व्याख्यात्रा अस्याः सर्वस्याः अपि प्रक्रियायाः इङ्गितम् अस्माकं कृते दत्तं। हृदयं लिखति इति हृल्लेखः, ततः अग्रे उक्तवान्, पश्यन्तु बालमनोरमायां, कर्मण्यण् नाम कर्मणि अण् अत्र विधीयते, नाम अत्र कृदन्तप्रक्रियाम् आदाय भवन्तः अस्य प्रक्रियाम् अवगच्छन्तु इत्यर्थः। अस्तु, तर्हि सूत्रे प्रथमः शब्दः यः परतः अपेक्षितः सः लेख इति शब्दः, तत्परतः अस्माभिः अत्र व्यवस्था दृष्टा। इदानीं तत्र द्वितीयं शब्दं पश्यामः। द्वितीयः शब्दः अस्ति तत्र यत् इति। तेन प्रत्ययः, यत् इति कश्चन प्रत्ययः तत्र ग्राह्यः किल। अतः तत्र रूपं साध्यते हृदयस्य प्रियं हृद्यम् इति। तदेव हृदयस्य प्रियम् इत्यस्मिन् अर्थे हृदय इति शब्दात् प्रिय इति शब्दः तत्र यत् इति प्रत्ययः भवति। टीकाकारः कथयति हृदयस्य प्रियः इति यत् प्रत्ययः। तद्धितेषु एकं सूत्रम् एव अस्माभिः पठिष्यते। तत्र हृदयस्य प्रियः इत्यस्मिन् अर्थे हृदयस्य प्रियं यत्किमपि, अस्माभिः नपुंसकलिङ्गे उदाहरणं साध्यमानं वर्तते इति कृत्वा हृदयस्य प्रियम् एवं रीत्या तत्र विग्रहः स्थाप्यते। तत्र षष्ठ्यन्तात् हृदयज्ञस् इत्यस्मात् हृदयस्य प्रियः इत्यनेन सूत्रेण यच्च सूत्रम् अस्माभिः तद्धितेषु पठिष्यते, तेन सूत्रेण यत् इति प्रत्ययः यतः य इति अवशिष्यते। एवं किल। अतः हृदय या इत्यवस्थायां तत्र हृदयस्य हृल्लेखयदण्लासेषु इत्यनेन सूत्रेण तत्र हृदय इति शब्दस्य स्थाने हृद् इति आदेशो भवति। अतः हृद् य मेलनेन हृद्या सु अम्
पूर्वरूपं हृद्यम् इति। शृणुमः खलु प्रयोगं वयम्? अतीव हृद्यं पद्यम् अस्ति, भवान् तु मम हृद्यः अस्ति, अतः नाम हृदयस्य प्रियः इति अर्थः तत्र भवति इति। यत् इति प्रत्ययः वर्तते, प्रत्ययग्रहणे तदन्ताः ग्राह्याः इति तु तत्र उत्तरपदाधिकारे नान्तर्भवति इति अस्माभिः तत्र घरूपकल्पः इति सूत्रव्याख्यायां पठितं। तच्च सिद्धान्तशः अत्र अस्मिन् सूत्रे प्रतिपादयिष्यते। उत्तरपदे तत्र प्रत्ययग्रहणे तदन्ताः ग्राह्याः इति न भवति इत्यत्र परिभाषा अत्र वक्ष्यते। तस्याः परिभाषायाः अत्र अस्माभिः विस्तरेण चर्चा करिष्यते। घरूपकल्प इत्यत्र इति सूत्रस्य व्याख्यावेलायाम् अपि अस्माभिः दृष्टमेव यत् तत्र नाम उत्तरपदाधिकारे तत्र तदन्तविधिर्न भवति। नाम प्रत्ययग्रहणे यस्मात् स विहितः तदादेस्तदन्तस्य ग्रहणम् इति नियमः उत्तरपदाधिकारे न प्रवर्तते। स च विषयः अचिरेण अत्रैव अचिरेणैव अस्माभिः मूले एव पठिष्यते। अस्तु, आदौ अवशिष्टानि उदाहरणानि साधयामः। अत्र अयं विचारः मया कुतः उक्तः यत् इति कश्चन प्रत्ययः वर्तते। यथा पूर्वं घरूपकल्प एते प्रत्ययाः पठिताः, अतः यत् इति कश्चन प्रत्ययः वर्तते। अतः भवन्तः तं प्रत्ययं दृष्ट्वा अत्र शङ्कां न कुर्युः यदत्र यदन्तं प्रातिपदिकं किमपि ग्राह्यं न। यथा विचारः घरूपकल्प इत्यत्र तत्प्रत्ययत्रयमादाय अस्माभिः कृतः, तद्वदेव अत्रापि विचारः कर्तव्यः इत्यर्थः। समीचीनम्। अस्तु, तर्हि अग्रे किं कथयति तत् पश्यन्तु। हार्दम् इति अग्रिमः शब्दः वर्तते सूत्रे यण इति न अण इति। सोऽपि प्रत्ययः एव। तर्हि तत्र हृदयस्य इदं हार्दम् इति वक्तव्यम् इति विग्रहः कर्तव्यः। अतः हृदयशब्दात् अत्र अण इति प्रत्ययः भवति। सूत्रं भवति तस्येदं। तच्च सूत्रम् अस्माभिः तद्धितेषु पठिष्यते। समीचीनम्। अतः तस्येदम् इत्यनेन अणि सति का स्थितिः लभ्यते? हृदय अण। हृदय अण इत्यवस्थायां हृदयस्य हृल्लेखे दण्लासेषु इत्यनेन सूत्रेण हृदय इति शब्दस्य स्थाने हृद् इति आदेशः भवति। अतः हृद् अण। अण अस्ति णित् इति कारणात् तत्र हृद् इत्यत्र विद्यमानः यः आद्यः अच् तस्य तद्धितेषु चामादेः इत्यनेन सूत्रेण वृद्धिः जायते। एवं किल? अतः हृ इत्यत्र ऋवर्णस्य स्थाने आर् इति वृद्धिः जायते। कुतः? णित् इति प्रत्ययः परतः अस्ति इति कृत्वा। समीचीनम्। अतः प्रकृते तत्र वृद्ध्या हार्द हार्द तस्य स्थाने हार्द इति शब्दातस्तु सुप्रत्ययः तस्य स्थाने अमादेशः पूर्वरूपं हार्दम् इति सिद्ध्यति इत्यर्थः। समीचीनम्। एवं न च भवन्तः तत्र हृल्लेखः इत्यत्र लिखधातोः अणिपरतः लिखधातौ अपि वृद्धिः कुतः न जाता इति तथा शङ्का न कर्तव्या। तत्र गुणः एव भवति। कुतः? तत्र लिख् इति धातुः वर्तते, अत्र हृद् इति धातुः नास्ति।
अत्र तु हृदय इति शब्दस्य स्थाने विहितः कश्चन हृद् इति शब्दः, सः शब्दः धातुर्न, एवं किल। किञ्च तत्र प्रत्ययः कृत् प्रत्ययः अण्, अत्र प्रत्ययः तद्धितप्रत्ययः, तद्धिते परतः आद्यस्य अचः, तद्धिते ङितिणिति च प्रत्ययपरतः अथवा कस्मिंश्चिदपि ङितिणिति परतः तत्र कस्यचित् शब्दस्य आद्यस्य अचः वृद्धिः भवति इति। तच्च कस्यचित् शब्दस्य वृद्धिः उच्यते, एवं किल। अत्र तु धातुः वर्तते, अतः तत्र पुगन्तलघुपदस्य च इत्यनेन गुणः एव भवति। क्व हृल्लेख इति, तत्र लिखधातोः अणिपरतः। अतः एतादृश्यां शङ्कायां जातायां तर्हि भवन्तः एकवारं पुगन्तलघुपदस्य च इति सूत्रम्, अपि च तद्धितेषु चामादेः इति सूत्रस्य च अर्थं सूक्ष्मतया पश्यन्तु। भेदः स्पष्टः भविष्यति, भ्रमः अपि च न भविष्यति। अस्तु, तर्हि द्वितीयम् उदाहरणं साधितम् अस्माभिः हार्दम् इति। अग्रे तृतीयः विषयः नाम तत्र परतः ये अपेक्षिताः सन्ति तेषु अग्रिमः कः? प्रथमः पठितः लेख, द्वितीयः पठितः यत्, तृतीयः पठितः अण्, अन्तिमः वर्तते अधुना लास इति। कथयति हृल्लास इति उदाहरणं कथयति खलु मूले। व्याख्याता किं कथयति? हृल्लास इति घयन्तोऽयम् इति भावः। नाम लास इति शब्दः यः वर्तते सः घञ् प्रत्ययान्तः वर्तते। लसधातोः, लसविलसने इति धातोः तत्र घयन्तः शब्दः सिद्धः भवति लास इति। समीचीनं। तर्हि तत्र हृदयस्य लासः एवं रीत्या तत्र विग्रहः क्रियते। हृदयस्य हर्षविशेषः अथवा हृदयस्य शब्दविशेषः इत्येतेषु अर्थेषु अयं शब्दः व्यवह्रियते। तर्हि हृदयस्य लासः एवं रीत्या विग्रहः क्रियते। षष्ठ्यन्ततया तत्र अलौकिकविग्रहः हृदय, तत्र हृदय ङस् लाससु, षष्ठी इत्यनेन तत्पुरुषसमासः, प्रातिपदिकसंज्ञा सुब्लुक् हृदय लास इत्यवस्थायां हृदय इत्यस्य शब्दस्य स्थाने हृद् इति आदेशः। हृद् लास तोर्डि इत्यनेन सूत्रेण परसवर्णत्वात् हृद् इत्यत्र विद्यमानस्य द इति वर्णस्य स्थाने ल इति आदेशो भवति। हृल् लास, हृल्लास इति प्रयोगः सिद्धः भवति, हृल्लासः इति। समीचीनं। ततश्च सूत्रे उक्तेषु चतुर्षु शब्देषु परतः हृदयस्य हृदादेशस्य सर्वाणि अपि उदाहरणानि अस्माभिः दृष्टानि। हृल्लेखः, हृद्यं, हार्दं, हृल्लासः। अत्र एकः विषयः हार्दम् इति सन्दर्भे वक्तुम् इष्यते। केचन हार्दिकम् इति प्रयोगं कुर्वन्ति। तत्र हार्दिकं, हार्दिक्यः शुभकामनाः इति कथयन्ति, अथवा भवतां हार्दिकं स्वागतम् इति कथयन्ति। सः प्रयोगः न युज्यते। हृदयस्य स्थाने हृद् इति आदेशः भवति अणप्रत्यये परतः। तत्र हार्दिक इत्यत्र तु ठक् किमपि श्रूयते परतः, ततः तत्परतः हृदयस्य स्थाने हृद् इति आदेशो न भवति। अतः सः प्रयोगः असाधुः इति कृत्वा अस्माभिः तस्य व्यवहारः न कर्तव्यः इति। हार्दं, हार्दः, हार्दी इति त्रिषु लिङ्गेषु सर्वेषु वचनेषु सर्वासु च विभक्तिषु एषः प्रयोगः अस्माभिः कर्तव्यः। बहवः हिन्दीभाषायां व्यवह्रियमाणम् अथवा भाषान्तरेषु अपि श्रूयते। व्यवह्रियमाणम् एतद् हार्दिक इति शब्दं संस्कृते अपि व्यवहरन्ति, परन्तु संस्कृते तस्य प्रयोगस्य श्रवणं न भवति, न च शिष्टप्रयोगः तादृशः कश्चन दृश्यते। अतः तत्र किञ्चित् भवन्तः
अवधानं कुर्वन्तु प्रयोगवेलायां ये च उच्चारयन्ति तान् सूत्रपूर्वकं बोधयन्तु च। अत्र एवं रीत्या कश्चन दोषो भवति, अतः हार्द इति शब्दः प्रयोक्तव्यः इति। समीचीनम्। अग्रे कथयति, तत्र लेख इति अणन्तस्य ग्रहणं कुत्र उक्तं? व्याख्याता कथयन्नस्ति, मूले उक्तं खलु, मूले पश्यन्तु। लेख इति अणन्तस्य ग्रहणं, लेख इति शब्दः यः पठितः सूत्रे सः अणप्रत्ययान्तः इत्यर्थः। एवं किल? नाम यद्यपि लेख इति शब्दः प्रत्ययान्तरेणापि साधयितुं शक्यते, लिखति इति लेखः इत्यपि भवितुम् अर्हति। तत्र यद्यपि हृदयं लिखति इति हृल्लेखः इत्यस्मिन् अर्थे एव अत्र अणप्रत्ययोपि कृतः, परन्तु अत्र तु अण कृतप्रत्ययः विहितः। अन्येन कृतप्रत्ययेन स्वतन्त्रः लेखः इति शब्दः अपि सिद्ध्यति। लिख्यते अनेन, लिखति इति लेखः, लिख्यते इति लेखः इत्यपि भवितुम् अर्हति। विविधाः व्युत्पत्तीः विविधांश्च प्रत्ययान् आश्रित्य लेख इति शब्दस्य सिद्धिः अर्हति भवितुं, परन्तु प्रकृते लेख इति शब्दः अण्णन्तः एव गृह्यते, नाम अणप्रत्ययान्त एव गृह्यते इति। एवं किल? कथयति घञ् तु हृदयलेखः इति। नाम घञ् प्रत्ययः अत्र यदि उच्येत, लिख्यते इति लेखः कस्मिंश्चित् अर्थान्तरे, तत्र लिखति इति लेखः इति अर्थः तर्हि न स्यात्। लिख्यते इति लेखः इति वा अर्थः तत्र स्यात्। कर्मणि घञ् वा भावघञ् वा अथवा प्रकारान्तरेण विहितः घञ् वा, तत्र तु हृदयलेखः इत्येव भवति। एवं किल? तर्हि किं कथयति? तत्र व्याख्यातारमपि पश्यन्तु। लेख इति अण्णन्तस्य ग्रहणमिति अणप्रत्ययसाहचर्यात् इति प्राञ्चः। नाम प्राचीनाः तत्र कथयन्ति, नाम अणप्रत्ययः अत्र, नाम कुतः अत्र अणप्रत्ययः एव गृह्यते, क्व? नाम अणप्रत्ययान्त एव तत्र लेख इति शब्दः प्रकृतसूत्रे गृह्यते इत्यत्र प्राञ्चः। नाम प्राचीनाः तत्र काञ्चित् युक्तिं दर्शयन्ति। का सा युक्तिः इति चेत् अणप्रत्ययसाहचर्यात् इति तत्र युक्तिः भवति। नाम तत्र अण् इति प्रत्ययः साक्षादेव पठितः वर्तते, क्व? हृल्लेख यदण्लासेषु, तत्र अण् इत्यस्यापि अन्तर्भावः दृश्यते। एवं किल? अतः साक्षादेव पठितः इति कृत्वा तत्र तस्य साहचर्यत्वात् सहचरितस्य एव तत्र ग्रहणं भवति लेखशब्दस्य प्रत्ययनिर्णये। सहचरितयोः सहचरितस्यैव ग्रहणम् इति कश्चन न्यायः अपि वर्तते। घञ् अत्र सहचरितः नास्ति, नाम सहचरितो नाम एतैः सह न पठितः वर्तते। कः घञ्? तर्हि लेख इत्यनेन सह, नाम अस्मिन् सूत्रे एव कः पठितः वर्तते? अण् इति पठितः वर्तते। अतः अण् इति सहचरितः वर्तते इति कृत्वा सहचरितः एव प्रत्ययः लेख इत्यस्मिन् शब्दे अपि अस्ति इति अस्माभिः बोध्यम्। लास् इत्यत्र तु तथा नास्ति। व्याख्यात्रा यदुच्यते, व्याख्यात्रा किमुक्तम् उपरि? तत्र घयन्तोऽयम् इत्युक्तं। यद्यपि मूले तु तस्य घयन्तता वर्तते, अण्णन्तता वर्तते इति नोक्तम्। अतः व्याख्यात्रा लास् इति तु तत्र घयन्तता उक्ता। तर्हि भवन्तः प्रश्नं कुर्युः, किं लास् इत्यत्र सहचरितता नास्ति वा?
साहचर्यं नास्ति वा कस्य अणः, अतः लास् इत्यस्यापि अण्णन्तत्वं कुतः न स्वीक्रियते, घञ्यन्तत्वम् एव कुतः स्वीक्रियते इति चेत् तत्र अस्माभिः प्रत्ययभेदे कः अर्थभेदः जायते इति द्रष्टव्यं। लास् इत्यत्र लसधातोः घञ् प्रत्ययः विहितः अथवा उच्यमानः अस्ति व्याख्यात्र, यद्यपि मूलेनोक्तम् इदम् इत्यपि अवगच्छन्तु। व्याख्यात्र लास् इत्यत्र घञ् इति प्रत्ययः यदि उच्यमानः वर्तते तर्हि सः घञ् प्रत्ययः किमर्थम् उच्यमानः वर्तते, कुतः अणप्रत्ययेन एव तत्र सिद्धिर्न जायते इति एतदर्थं घञ्प्रपञ्चः अपि सर्वोऽपि द्रष्टव्यः, अणप्रपञ्चः अपि सर्वः द्रष्टव्यः, ततः परं निर्णेतव्यम्। अणप्रत्ययस्य विधाने यदि यत्र काचित् समस्या जायमाना भवति इति पश्येम तर्हि सहचरितासहचरितयोः सहचरितस्यैव ग्रहणमिति न्यायस्य अनित्यत्वात् लास् इति अण्णन्तत्वं न गृह्यते इति वक्तुं शक्यते। यदि अणप्रत्ययान्ततया लास् इत्यस्य ग्रहणे न भवति यः कोऽपि दोषः तर्हि चिन्ता नास्ति, तमपि अण्णन्तं गृह्णीयाम। परन्तु व्याख्यातुः किमपि स्वारस्यं स्यात् यत्तेन घयन्तोऽयम् इत्युक्तम्, अथवा उद्ग्रन्थे कदाचित् अयं विषयः स्यात्, शेखरादयः विषयाः द्रष्टव्याः। अस्तु, यद्यपि सद्यः अस्माकं लासशब्दमादाय विचारः नास्ति, अस्माकं विचारः तु लेखशब्दमादाय वर्तते, यतः तस्य तत्र अण्णन्ततया अस्माभिः कश्चन सिद्धान्तः अस्ति प्रतिपादनीयः। एतादृशी शङ्का कदाचित् मनस्सु जायेत भवताम्, अतः तस्याः शङ्कायाः परिहारार्थं किञ्चित् उक्तं तावदेव। नाम साहचर्यनियमः किं लेखशब्दविषये एव वा अथवा लासशब्दविषये एव वा? शब्दविषये साहचर्यनियमस्य सद्यः अपेक्षा नास्ति, यतः साहचर्यनियमम् आदाय वयं लेखशब्दं पुरस्कृत्य कञ्चन सिद्धान्तम् अत्र आविष्करिष्यामः। सः सिद्धान्तः नाम काचित् परिभाषा वर्तते इत्यर्थः। अतः तस्याः परिभाषायाः ज्ञापनम् इतः एव भवति। नाम हृदयस्य हर्लेख इति सूत्रादेव सा परिभाषा ज्ञापिता भवति इति कश्चन विषयः अग्रे द्रष्टव्यः वर्तते। अतः सद्यः लेख इत्यत्रैव प्राधान्येन बुद्धिं कुर्मः। अस्तु, किं कथयति? लेख इति अण्णन्तस्य ग्रहणम् अणप्रत्ययसाहचर्यादिति प्राञ्चः, नाम प्राचीनानां मतं प्रदत्तवान्। नाम तत्र अण् इति साहचर्यद्वारा लेख इत्यत्रापि अण्णन्तता एव गृह्यते इत्यर्थः। अग्रे कथयति व्याख्यानादिति तत्त्वं, नाम व्याख्यानात् एव तत्र उच्यते। तादृशं व्याख्यानं तत्र क्रियते। व्याख्यानं किमर्थं क्रियते नाम तस्य अण्णन्तता एव प्रतिपाद्यते कुतः इत्यसौ विषयस्तु अचिरेण अस्माकं स्पष्टः भविष्यति। किं कथयति अग्रे? तर्हि लेखग्रहणमेव व्यर्थं। यदि लेखशब्दः अण्णन्तः अस्ति इति भवद्भिः उच्येत तर्हि तस्य प्रयोजनं किं? तत्तु व्यर्थं किल इत्येतत् कथयति। अणैव सिद्धेः इत्यत आह, नाम अणप्रत्ययद्वारा एव तस्य सिद्धिर्जायते खलु। अतः नाम यदि अण्णन्तः एव तर्हि तत्र लेखशब्दः एव न पठनीयः। यदि लेखशब्दः अण्णन्तः तर्हि किं प्रयोजनं? हृदयस्य हृद्यदण्लासेषु इति सूत्रं कुर्वन्तु। हृदयस्य हृद् यदण्लासेषु इति वक्तव्यं। लेखशब्दः न पठनीयः। कुतः? लेखशब्दस्य स्वीकारः तत्र घयन्तत्वेन एव अण्णन्तत्वेनैव भविष्यति। कुतः पृथक्तया लेख इति शब्दः पठनीयः अण्णन्तः? यदि अण्णन्तः एव सः कथयति अणा एव सिद्धेः इत्यतः आह, अतः उक्तवान्। अतः कथयति किं? ज्ञापकमिति। मूले पश्यन्तु, कथयति
लेख इति अण्णन्तस्य ग्रहणं घञ् तु हृदयलेखः अस्तु इति पूर्वमुक्तं। नाम घञ् परतः तु हृदयलेखः भवति। घञ् प्रत्ययः यदा परतः भवति तदा हृदयस्य हृदिति आदेशः न भवति। सः तु विषयः स्पष्टः। अस्तु, अग्रे किमुक्तं? लेखग्रहणं ज्ञापकम् इत्युक्तं। नाम लेखग्रहणं व्यर्थं सद् अत्र ज्ञापयति। किं ज्ञापयति इति चेत् उत्तरपदाधिकारे तदन्तविधिर्नास्ति इति। नाम उत्तरपदाधिकारे अस्मिन् तदन्तविधिर्न भवति इत्यर्थः। न वा? नाम उत्तरपदाधिकारे अत्र प्रत्ययग्रहणे यस्मात् स विहितः तदादेस्तदन्तस्य ग्रहणम् इति नियमः न प्रवर्तते। उत्तरपदस्य अधिकारः उत्तरपदाधिकारः, तस्मिन् उत्तरपदाधिकारे सप्तम्यन्तं पदं तदन्तविधिर्नास्ति। तदन्तस्य विधिः तदन्तविधिः। प्रथमान्तं पदं नास्ति। नास्ति इति तत्र न अस्ति, न इति अव्ययपदम्, अस्ति इति क्रियापदम्, असभुवि इति धातोः इति परिभाषायाः पदच्छेदः। षड्विंशी परिभाषा एषा भवति। उत्तरपदाधिकारे तदन्तविधिर्नास्ति इति कथयति अग्रे व्याख्यातारं पश्यन्तु। समीचीनं। ज्ञाप्यांशमाह। नाम ज्ञापकमिति आदौ उक्तं। ज्ञापकं यदि लेखग्रहणं सूत्रे भवति तर्हि ज्ञाप्यं किं? नाम एतेन ज्ञाप्यंशेन किं ज्ञाप्यते इति चेत् उत्तरपदाधिकारे तदन्तविधिर्नास्ति इति परिभाषा ज्ञाप्यते इत्यर्थः। कथयति तत्फलं तु घरूपकल्पग्रहणे तदन्तविध्यभावः इति अस्माभिः पूर्वं चर्चितं खलु। नाम घ इति प्रत्ययः पठितः, तत्र रूपप् इति प्रत्ययः पठितः, कल्पप् इति प्रत्ययः पठितः। तर्हि घ प्रत्ययान्ताः शब्दाः परतः भवेयुः इति नास्ति तत्र अर्थः। अपि तु घ प्रत्ययः एव परतः भवतु। नाम घसंज्ञकः प्रत्ययः तरप् तमप् च इति प्रत्ययः एव परतः भवतु। एवमेव रूपप् इति प्रत्ययः एव परतः भवतु। एवमेव कल्पप् इति प्रत्ययः एव परतः भवतु। अतः एव तत्र ब्राह्मणितरा, ब्राह्मणितमा, ब्राह्मणिरूपा, ब्राह्मणिकल्पा इत्यादीनि उदाहरणानि सिद्ध्यन्ति। एवं खलु। अतः एव तत्र तत्प्रत्ययत्रयसन्दर्भे उत्तरपदे इति न सम्बध्यते। यतः प्रत्ययाः पदत्वं न भजन्ते इति विषयः सर्वोऽपि अस्माभिः सूक्ष्मतया घरूपकल्पप् इति सूत्रपठनसमये पठितं। तत्र च पङ्क्तिः आसीत्, पश्यन्तु, भवन्तः स्मरेयुः। नाम तत्र इदमुक्तमासीत्, नाम हृदयस्य हृल्लेखे दण्डासेषु, पश्यन्तु, उपरिष्टात् तृतीयां पङ्क्तिमेव पश्यन्तु। हृदयस्य हृल्लेख इत्यत्र उत्तरपदाधिकारे प्रत्ययग्रहणे तदन्तग्रहणाभावः इति भाष्ये उक्तत्वात्। भाष्ये हृदयस्य हृल्लेख यदण्डासेषु इत्यस्मिन् सूत्रे लेख इति अण्णन्तस्य ग्रहणात् उत्तरपदाधिकारे तदन्तविधिर्न भवति इति परिभाषा ज्ञाप्यते इत्यर्थः। अस्याः परिभाषायाः तत्र किं कथितवान् व्याख्याता? तत्फलं तु घरूपकल्पग्रहणे तदन्तविध्यभावः। नाम अस्याः परिभाषायाः फलं तत्र प्रत्ययान्तानां ग्रहणं न भवतु, प्रत्ययाः एव साक्षात् गृहीताः भवन्तु, प्रत्ययग्रहणे दन्ताः ग्राह्याः इति परिभाषायाः प्रवृत्तिः न भवतु इति फलं वर्तते इति। परन्तु प्रकृतेपि फलं वर्तते। अस्मिन् सूत्रेपि फलं वर्तते। पश्यन्तु, अस्मिन् सूत्रेपि अण इति ग्रहणं कृतं खलु। अण्णन्तस्य उदाहरणं किं दृष्टम् अस्माभिः? हार्दम् इति। तर्हि तत्र हृदयशब्दात् अण इति प्रत्ययः कृतः। नाम साक्षात् प्रत्ययः एव गृहीतः। अण्णन्तं तु किमपि न गृहीतं किल। हृदयशब्दात् परतः अण्णन्तं अण्णन्तं शब्दस्वरूपं तु न गृहीतं खलु।
नाम अत्रापि प्रत्ययग्रहणे यस्मात् स विहितः इति अत्रापि सा परिभाषा नोपस्थिता। कुतः? उत्तरपदाधिकारे तदन्तविधिर्नास्ति इति नियमबलात्। अन्यथा अत्रापि अण्णन्तस्य ग्रहणं स्यात् कदाचित्। अतः न केवल न अस्याः परिभाषायाः, कस्याः परिभाषायाः? उत्तरपदाधिकारे तदन्तविधिर्नास्ति इत्यस्याः परिभाषायाः फलं न केवलं तत्र अस्माभिः घरूप इत्यादिषु पठनीयं, परन्तु समग्रे अपि उत्तरपदाधिकारे अयं नियमः भवति। समग्रायापि उत्तरपदाधिकाराय अयं नियमः क्रियते। नाम उत्तरपदाधिकारे तदन्तग्रहणं न भवति इति। समीचीनम्। अतः लेखशब्देन लेखशब्दस्य अण्णन्तत्वादेव लेखशब्दे परतः तत्र हृदयस्य स्थाने हृदादेशः तत्र भवति इति कृत्वा इति चेत् तथा न वक्तव्यं। यतः अत्र प्रत्ययद्वारा प्रत्ययान्ताः न गृह्यन्ते, परन्तु शुद्धाः प्रत्ययाः एव गृह्यन्ते। अतः लेखशब्दः तत्र पठनीयः एव। अतः तत्र लेखशब्दे परतः हृदयस्य स्थाने हृदशब्दः तत्र हृदयस्य स्थाने हृद् इति आदेशः तत्र भवति। अपि च लेखग्रहणं तत्र एतां परिभाषाम् अपि ज्ञापयति। अन्यथा यदि उत्तरपदाधिकारे तदन्तानामपि ग्रहणम् अभविष्यत् तर्हि लेखशब्दम् एव किमर्थं पठति स्म सूत्रकारः, न वा? अतः अतीव विचिन्त्य लेखशब्दस्य पाठद्वारा स्वयं सूत्रकारेण एषः नियमः ज्ञापितः वर्तते यत् भोः उत्तरपदाधिकारे तदन्तविधिर्न भवति इति। अत्रत्यः विषयः पूर्णतया स्पष्टः तस्य एव भवति यः तदन्तविधेः परिचयम् आवहति। स्त्रीप्रत्ययप्रकरणे तत्र प्रत्ययग्रहणे यस्मात् स विहितस्तदादेस्तदन्तस्य ग्रहणम् इति परिभाषां च यः सम्यक्तया पठितवान् भवति। भवन्तः क्रमेण पठन्तः आगच्छन्तः वर्तन्ते इति कृत्वा भवतां निश्चयेन अत्र विचारस्य स्पष्टता जाता स्यात् इति अहं विश्वसिमि। यदि स्पष्टता न जाता तर्हि पुनः पुनः पठनीयं। सर्वान् प्रसङ्गान् बुद्धौ संस्थाप्य अस्माभिः विचारः कर्तव्यः इति। एतावान् विशेषः एतत् सूत्रगतः। इदानीम् अस्माभिः अग्रिमः विषयः अस्ति प्रवेष्टव्यः। अग्रिमः विषयः सूत्रमेव भवति साक्षात्। सूत्रम् एवं भवति। वा शोकश्निरोगेषु इति तस्य पदच्छेदः द्रष्टव्यः। वा इति अव्ययपदं भवति। शोकश्निरोगेषु इति सप्तमी विभक्तेः बहुवचनं भवति। तत्र पदच्छेदः द्रष्टव्यः शोकश्निरोगेषु इत्यस्य। शोकश्च श्ञञ्च रोगश्च। शोकश्निरोगाः तेषु शोकश्निरोगेषु इति तत्र सप्तम्यन्तमिदं सिद्ध्यति। समीचीनं। सप्तम्यन्तमिदं पदं भवति। अस्तु, तदेव इतरेतरयोगद्वन्द्वः भवति। इतरेतरयोगद्वन्द्वात् सप्तम्यन्तं भवति। हृदयस्य हृल्लेखदृढलासेषु इत्यस्मात् सूत्रात् हृदयस्य हृद् इति अनुवर्तते। उत्तरपदे इत्यस्य अधिकारस्तु वर्तते एव। व्याख्यातारं पश्यामः। सूत्रार्थं कृतवान् वा न वा? सौहार्द्यमिति नैव साक्षात् उदाहरणे प्रविशति। मूले पश्यन्तु। सूत्रार्थं कृतं वा न वा? सूत्रार्थः कृतः वा न वा? वा शोकश्निरोगेषु हृच्छोकः हृदयशोकः नैव, सोऽपि साक्षात् उदाहरणे प्रविशति।
अर्थात् सूत्रार्थकरणे नास्ति विशेषः इति। गतसूत्रात् हृदयस्य हृत् इति अनुवर्तते। तत्र गतसूत्रे परतः ये आसन् के, नाम परतः ये अपेक्षिताः भवन्ति स्म के, हृदय हृल्लेख यदण्लासाः, ते अत्र परिवर्तिताः तावदेव। अत्र इदानीं परतः के अपेक्षिताः? शोक इति, क्ष्ञै इति, क्ष्ञै इति प्रत्ययः, रोग इति च शब्दः। शोक इति शब्दः परतः अपेक्षितः, क्ष्ञै इति प्रत्ययः परतः अपेक्षितः, रोग इति च शब्दः परतः अपेक्षितः। तावदेव। निमित्तेषु अत्र परिवर्तनं तावदेव। पूर्वं निमित्तानि आसन् हृदय हृल्लेख यदण्लासादीनि। अत्र तु निमित्तशब्दाः शोकक्ष्ञै रोगाः इति त्रयः एव। कार्यं समानं, हृदयस्य स्थाने हृत् इति क्रियते, किञ्च विकल्पः अपि आरब्धः वर्तते। एतेन विकल्पेन तत्र भविष्यति हृदयस्य स्थाने हृद् इति आदेशः, नाम पक्षे हृदय इत्यपि स्थास्यति इत्यर्थः। समीचीनम्। अर्थात् शोकः, शोक, क्ष्ञै, रोग इत्येतेषु परतः हृदयस्य स्थाने विकल्पेन हृत् इति एषः आदेशः भवति इति सूत्रस्य अर्थः ज्ञातव्यः अस्माभिः। अस्तु, व्याख्यात्रा प्रथमम् उदाहरणं चर्च्यते वा? सौहार्द्यं नैव। प्रथमम् उदाहरणं त्यक्तवान्। प्रथमम् उदाहरणं वयं साधयामः। मूले उक्तं हृच्छोकः हृदयशोकः इति, एवं किल? अतः तत्र कथं विग्रहः कर्तव्यः? हृदयस्य शोकः, शोकः अर्थात् दुःखविशेषः, हृदयस्य शोकः हृच्छोकः। समीचीनं। तर्हि तत्र तदेव षष्ठीसमासः भवति। आदौ लौकिकविग्रहः, अलौकिकविग्रहः, षष्ठीसमासः, प्रातिपदिकसंज्ञा, हृदयशोक इति अवशिष्यते। हृदयशोक इत्यवस्थायां वाशोकक्ष्ञै रोगेषु इत्यनेन सूत्रेण तत्र हृदयस्य स्थाने हृद् इति आदेशः। समीचीनं। तत्र का स्थितिः जायते? हृद् शोकः इति। तत्र दकारः यः वर्तते, हृद् इति आदेशभूतः, दकारान्तः एषः आदेशः, तस्य स्थाने चुत्वं भवति। स्तोश्चुनाश्चुः हृद् शोकः इत्यवस्थायां जकारः लभ्यते। हृज् शोकः, तदनन्तरं तस्य चर्त्वं भवति, खरिच इति किल? जकारस्य स्थाने चकारः आयाति, हृज् शोकः। तदनन्तरं शकारः यः वर्तते, शोकः इत्यस्य यः श इति वर्णः वर्तते, तस्य स्थाने छकारः आयाति, हृज् छोक। तच्छिवः इति रूपं पठितं खलु, तादृशम् अत्र सन्धिकार्यं भवति। हृच्छोकः इति तत्र शब्दः इति रूपं सिद्ध्यति हृदादेशपक्षे। तत्र यस्मिन् पक्षे हृदादेशो न भवति तत्र तस्मिन् पक्षे तु हृदयशोकः इति वक्तुं नास्ति क्लेशः, सोऽपि प्रयोगः सिद्ध्यति। समीचीनं। ततः परे द्वितीयम् उदाहरणं पश्यामः। किं कथयति? सौहार्द्यं सौहृद्यं। द्वितीयः शब्दः कः उक्तः सूत्रे इति चेत् प्रत्ययः उक्तः, क्ष्ञै इति शब्दः न, प्रत्ययः उक्तः। इदानीं क्ष्ञै इति प्रत्यये परतः उदाहरणम् अस्माभिः साधनीयं वर्तते। किं तदुदाहरणं? सौहार्द्यम् इति। तर्हि तत्र सौहार्द्यं सौहृदयम् इति उदाहरणद्वयं साधनीयम् अस्ति। समीचीनं। तत्र सुहृदयस्य भावः कर्म वा, एवं विग्रहः क्रियते।
शोभनं हृदयं यस्य सः सुहृदयः। आदौ तु बहुव्रीहिः कर्तव्यः, ततः आरम्भः कर्तव्यः। समीचीनं। ततः सुहृदयस्य भावः अथवा सुहृदयस्य कर्म इत्यस्मिन् अर्थे तत्र सुहृदय इत्यस्मात् शब्दात् कथयति, व्याख्याता कथयति, पश्यन्तु। ब्राह्मणादित्वात् भावे श्ञै, नाम सुहृदयस्य भावः इत्यस्मिन् अर्थे ब्राह्मणादिगणे किं सूत्रमस्ति तत्र एकं गुणवचनब्राह्मणादिभ्यः कर्मणि च इति एकं सूत्रं। तेन सूत्रेण ब्राह्मणादित्वात् नाम ब्राह्मणादिगणे अस्य शब्दस्य पाठात्, कस्य, सुहृदय इति शब्दस्य पाठात् भावे श्ञै नाम भावार्थे तत्र श्ञै इति प्रत्ययः विधीयते। एवं किल। तर्हि का स्थितिः जायते? सुहृदय श्ञै इति। समीचीनं। तर्हि श्ञै प्रत्यये परतः अत्र हृदय इति यः शब्दः वर्तते तस्य स्थाने हृद् इति आदेशः भवति। केन? वाशोकश्ञै इत्यादिना सूत्रेण। सु तु तथैव तिष्ठति। बहुव्रीहि समासद्वारा लब्धः शोभनार्थे विद्यमानः सु इति तु तथैव तिष्ठति, तत्र नास्ति क्लेशः। एवं तर्हि सु इत्यस्य स्थाने हृदय इत्यस्य स्थाने हृद् इति आदेशः। का स्थितिः जाता? सुहृद् या इति स्थितिः जाता। एवं किल। सुहृद् य इत्यवस्थायां तत्र व्याख्यातारं पश्यन्तु। अग्रे सूत्रं यत् पठिष्यते तत् सूत्रं कथयन् अस्ति। किं कथयति? सूत्रमस्ति हृद्भगसिन्ध्वन्ते। समग्रं सूत्रमेवं भवति। हृद्भगसिन्ध्वन्ते पूर्वपदस्य च, हृद्भगसिन्ध्वन्ते पूर्वपदस्य च इति सूत्रं। तेन सूत्रेण उभयपदवृद्धिः भवति। श्ञै इति ङित् परतः वर्तते इति कृत्वा उभयपदवृद्धिः। उभयपद नाम यत् पदद्वयं श्ञै इत्यस्मात् प्रत्ययात् पूर्वं वर्तते तस्य पदद्वयस्यापि तत्र आदेः अचः वृद्धिः भवति। तत्र प्रथमं पदं किं? सु इति। द्वितीयं पदं किं? हृत् इति यल्लब्धं वर्तते अधुना हृदादेशानन्तरम्। अतः सुहृद् य इति श्ञयः य अवशिष्यते। षकारस्यापि इति संज्ञा भवति, ञकारस्यापि इति संज्ञा भवति, य इति अवशिष्यते। नाम य इति व्यञ्जनस्य अ इति अकारस्य च समुदायरूपः य इति प्रत्ययः अवशिष्यते इत्यर्थः। तर्हि का स्थितिः जायते? सुहृद् य आदिवृद्धिद्वारा सु इत्यत्र विद्यमानः नाम आदिवृद्धिः अपि उभयोः पदयोः नाम द्वयोः अपि पदयोः इत्यर्थः। तर्हि सु इत्यत्र विद्यमानः यः उ इति तस्य स्थाने औ इति भवति। हृद् इत्यत्र विद्यमानः यः ऋ इति वर्णः तस्य स्थाने आर् इति भवति। तर्हि का स्थितिः जायते? सौ ह आर् स च उरण् रपरः इति सूत्रबलात् भवति इति भवन्तः जानन्ति। आर् इति वृद्धिः। तर्हि सौहार्द्य सौहार्द्य इति सिद्ध्यति वा न वा? एवं तर्हि सौहार्द्य इत्यस्मात् शब्दात् सु इति प्रत्ययः भवति। तस्य स्थाने अमादेशः भवति। सौहार्द्यम् इति सिद्ध्यति। एवं किल। अतः तत्र एकः प्रयोगः तु सिद्धः। नाम सौहार्द्यम् इत्यत्र यत्र हृदय आदेशः भवति, यस्मिन् पक्षे हृदयस्य स्थाने हृद् इति आदेशः भवति। हृदयस्य स्थाने हृद् इति आदेशः वैकल्पिकः खलु, विकल्पेन खलु भवति। अतः तत्र उदाहरणान्तरं दृश्यते, प्रदीयते। किं? सौहृदयम् इति। अतः तत्र
तदेव हृदय इति शब्दात् सुहृदय इति शब्दात् श्ञै प्रत्ययः पूर्ववदेव सुहृदयस्य भावः अथवा सुहृदयस्य कर्म इति उभयोः अर्थयोः कस्मिंश्चिदपि अर्थे सुहृदयशब्दात् श्ञै इति प्रत्ययः कर्तुं शक्यते। अतः सुहृदय य इति स्थितौ तत्र सुहृदय इत्यत्र यः वर्तते अकारः तस्य सुहृदय इत्यत्र यकारोत्तरवर्ती यः अकारः वर्तते तस्य लोपः खलु कर्तव्यः केन यस्येति च किम् अवशिष्यते सुहृदय य इति अवशिष्यते। समीचीनं। ततः अत्र आदिवृद्धिः स्यात् वा? तर्हि आदिवृद्धिः केन तद्धितेष्वचामादे सौ हृदय य मेलनेन सौ हृदय य इत्यवस्थायां सौ हृदय। समीचीनं। सौहृदय्य इत्यस्मात् सूत्रात् सुप्रत्ययः अमादेशः पूर्वरूपं सौहृदय्यम् इति रूपं सिद्धं भवति। एवं किल? अत्र उभयपदवृद्धिः तु न शङ्कनीया। केन? हृद्भगसिन्ध्वन्त्वे पूर्वपदस्य च इत्यनेन सूत्रेण। कुतः? यतः हृद् इत्यस्य एव नाम इति शब्दे परतः एव नाम शै परतः हृद् इति शब्दः हृदयस्थानस्य आदेशभूतः यदा लब्धः भवति तदवस्थायामेव उभयपदवृद्धिः अत्र भवति। अतः सौहार्द्यम् इति सिद्ध्यति। सौहृदय्यम् इत्यत्र तु हृदयशब्दस्य स्थाने हृद् इति आदेशः एव नास्ति वा शोकश्ञै रोगेषु इत्यनेन विकल्पत्वात् पक्षे। अतः तत्र तु हृदय इत्यस्य हृद् इति आदेशः एव नास्ति, हृदय इत्येव शब्दः वर्तते। हृद्भगसिन्ध्वन्त्वे पूर्वपदस्य च इत्यत्र तु हृद् इति तत्र हृदन्तः यः शब्दः हृदन्तः शब्दः कः? सुहृद्। तत्र पूर्वं पठितम् अस्माभिः खलु नाम हृदयस्य स्थाने हृद आदेशानन्तरं सुहृद् इति आयाति किल। अतः हृदन्तस्य शब्दस्य एव उभयपदवृद्धिः इति। अत्र तु हृदन्तः शब्दः नास्ति, अत्र तु हृदयान्तः शब्दः वर्तते शै परतः, सः कः? सुहृदय इति। अतः अत्र तु उभयपदवृद्धिः न शङ्कनीया। अतः कः प्रयोगः? सौहृदय्यम् इत्येव तत्र प्रयोगः भवति। सौहार्दय्यम् इति तु न शङ्कनीयम्। अतः प्रयोगद्वयमेव अस्माभिः व्यवहर्तुं शक्यते। इदं भवतः सौहार्द्यम् अथवा इदम् अस्माकं सौहार्द्यं वर्तते इति वा, अथवा तत्र सुहृदयस्य भावः अयम् अर्थात् सौहार्द्यम् अत्र वर्तते इति प्रयोक्तुं शक्यते। अथवा लोके सौहृदय्यं दृश्यते इति वा तत्र प्रयोगः कर्तुं शक्यते। एवं किल इति द्वितीयम् उदाहरणमपि दृष्टम्। व्याख्याता किमपि कथयति खलु भावेशै हृच्छब्दत्वाभावात् आदिवृद्धौ यस्येति चैति लोपे रूपमिति भावः किं सौहृदय्यम्। अत्र तदेव एषा रूपसिद्धिः अस्माभिः सर्वापि कृता। तदेव गुणवचनब्राह्मणादिभ्यः कर्मणि च इत्यनेन सूत्रेण भावे वा कर्मणि वा शै प्रत्यये सति हृच्छब्दत्वाभावात् नाम यस्मिन् पक्षे हृदादेशो न भवति तस्मिन् पक्षे आदिवृद्धौ यस्येति च इति कृत्वा तत्र सौहृदय्यम् इति रूपं लभ्यते इति अयं विषयः विस्तरेण अस्माभिः पठितः एव। एवञ्च सूत्रस्यास्य उदाहरणद्वयम् अस्माभिः साधितं विकल्पत्वेन। तत्र रोगशब्दे परतः अपि उदाहरणं भवति। हृद्रोगः इति वा हार्ट् अटैक्, लो ब्लड् प्रेशर् अथवा है ब्लड् प्रेशर् इत्यादीनि नामानि भवन्ति खलु येषां रोगाणां।
तद् हृद्रोगः हृदयरोगः तत्रापि विग्रहः कथं हृदयस्य रोगः पक्षे तदेव तत्र हृदयस्य रोगः इति समासे कृते सति रोगशब्दे परतः हृदय इति शब्दस्य स्थाने विकल्पेन हृद् इति आदेशः अतः हृद् इति आदेशपक्षे हृद्रोगः इति सिद्ध्यति यत्र हृदादेशो न भवति यस्मिन् पक्षे तत्र हृदयशब्दः तथैव तिष्ठति अतः हृदयरोगः इत्यपि प्रयोगः भवति उभयथापि प्रयोगो भवति इति अग्रे किमपि कथयन् अस्ति किं कथयन् अस्ति व्याख्याता मूले किमपि उक्तं व्याख्यात्रा तु समापितं हृदयशब्दपर्यायः हृच्छब्दोऽप्यस्ति इति तेन सिद्धे प्रपञ्चार्थमिदम् नाम तत्र हृदयशब्दस्य हृदादेशः एव कर्तव्यः इति अपेक्षा नास्ति तत्र हृद् इति स्वातन्त्र्येण अपि एकः शब्दः वर्तते इति एवं खलु अत्र काशिकायामपि अयं विषयः उक्तः हृत्शब्दः प्रकृत्यन्तरम् अस्ति तेनैव सिद्धे विकल्पविधानं प्रपञ्चार्थम् नाम विकल्पः यः आरब्धः वाशोकृष्णीरोगेषु अतः काशिकायाः एव सिद्धान्तम् अत्र लिखति एषः दीक्षितः नाम हृदयशब्दपर्यायः हृच्छब्दोऽप्यस्ति नाम कश्चन स्वतन्त्रः हृद्शब्दः अपि अस्ति अतः तेनैव अत्र विकल्पः सिद्धः भवति तर्हि तेनैव विकल्पे सिद्धे प्रपञ्चार्थं नाम इतोपि स्पष्टतार्थम् एषः विषयः उक्तः सूत्रकारेण वाशोकश्ञैरोगेषु इति अतः अत्र सूत्रकारः हृच्छब्दः इति स्वातन्त्र्येण शब्दः वर्तते इति न जानाति इति न अतः तस्य इतोपि अर्थविस्तारार्थं सः कथितवान् तर्हि भवन्तः अत्र इदमपि न शङ्कन्तां यत् गौरवं भवति खलु इति चेत् एतादृशसन्दर्भे मुनिः स्वतन्त्रः इत्येव उच्यते अस्तु एतावान् विशेषः अत्र पठितः इति अत्रैव अस्य पाठस्य उपसंहरणं भवति एवञ्च चतुर्थः पाठः एषः समासाश्रय विधिप्रकरणस्य समाप्तिं गच्छति अग्रिमं सूत्रमादाय अग्रिमे पञ्चमे पाठे उपस्थिताः भविष्यामः अत्रैव मङ्गलं क्रियते मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते सर्वेभ्यः श्रोतृभ्यः नमः।